ऋणग्रस्तरणान्तु ऋणमुक्तिः कथं भवेत्। ब्रह्मवाचः वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। श्रीमदाङ्गारकस्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् अंगारको देवता मम ऋणविमोचनार्थे जपे विनियोगः। ध्यानम् रक्तमाल्याम्बरधरः शूलसिक्तिगदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मज कुजो भौमो भूमिजो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत्। ऋणाञ्च जायते तस्य धनं प्राप्नोत्य संशयम्। अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपगुडोदकैः मङ्गलं पूजयित्वा तु दीपं दत्त्वा तदन्तिके ऋणरेखाः प्रकर्तव्या अंगरेण तदग्रतः। ताश्च प्रामार्जयेत् पश्चात् वामपादेन संसृशन्। मूलमन्त्रः अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विमोचय। एवं कृतेन सन्देहो ऋणं हि त्वधनी भवेत्। महतीं श्रियमाप्नोति ह्यपरो धनदो यथा। अर्घ्यम् अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विमोचय। भूमिपुत्र महातेज स्वेदोद्भव पिनाकिनः। ऋणर्तस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। ప్రతిరోజు అంగారక స్తోత్ర పారాయణ చేసినవారు విన్నవారు రుణ విముక్తులవుదురు.